वाघो वृषः किमथ वेदृशमङ्गलैस्ते। नित्यं यदङ्कनिलयाखिलमङ्गलाम्ब श्रीरामनाथ भुवनावन जागरूक। निद्राछलेन तदलं दिश दर्शनं नः। बुद्ध्यस्वदेव नयनोन्मिषितेन तेद्य सर्वे सुरा निजकृति प्रसृता भवन्तु। धर्म्य प्रवृत्तिरपि सर्वजनोऽत्र भूयात्। ते रामनाथ वृषकेतन सुप्रभातम्। रामा सहस्रश इमे भववार्धिसेतुम् तिष्ठन्ति बन्धुमिह ते।